श्री गुरुभ्यो नमः। स्वात्मारामं निजानन्दं शोकमोहविवर्जितं स्मरामि मनसा नित्यं वेङ्कटाचलदेशिकम्। श्री वेङ्कटाचल अवधूत अष्टकम्। निर्ममं निरहङ्कारं समलोष्टाश्मकाञ्चनं समदुःखः सुखं धीरं ह्यवधूतं नमाम्यहं। नाहं देहो न मे देहो जीवो नाहम् अहं हि चित् एवं विज्ञाय सन्तुष्टं ह्यवधूतं नमाम्यहं। ज्ञानाग्निदग्धकर्माणां कामसङ्कल्पविवर्जितं हेयोपादेयहीनन्तं ह्यवधूतं नमाम्यहं। नृवनिन्दा प्रशंसाभ्यं यस्य विक्रयते मनः आत्मक्रीडं महात्मानां ह्यवधूतं नमाम्यहं। द्वेषं नास्ति प्रियं नास्ति यस्य शुभाशुभं भेदज्ञानविहीनन्तं ह्यवधूतं नमाम्यहं। यो हि दर्शनमात्रेण पवते भुवनत्रयं पावनं जगमं तीर्थं ह्यवधूतं नमाम्यहं। निष्कलं निष्क्रियं शान्तं निर्मलं परमामृतं सक्करायपुरीवासं ह्यवधूतं नमाम्यहं। नित्यानन्दरूपं अवधूतरूपं गुरुस्वरूपम् आत्मरूपम् अखण्डस्वरूपम् आधाररूपम् आनन्दरूपं शरणं प्रपद्ये। ओम श्री वेंकटाचल अवधूताय नमः।